शीतलाष्टकम्। अस्य श्री शीतलास्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः। शीतला देवता लक्ष्मीर्बीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्त्यर्थे जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु ध्यात्वा सम्पूजयेन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस स्वामाहुर्जीवनौषधम्। शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानान् त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीन् नान्यां पश्यामि देवताम्। मृणालतन्तुसदृशीन् नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चिन्तयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोगर्धभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाकन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुं न जायते। शीतलाष्टकमेवेदन् न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। श्रीस्कान्दपुराणे शीतलाष्टकं सम्पूर्णम्।